वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति पञ्चविंशतितमं सत्रम्। पूर्वतने चतुर्विंशतितमे सत्रे वयम् अन्ते कश्चित् व्यापारी सम्यक् व्यापारं करोति स्म इति वाक्यस्य विषये चिन्तनं कृतवन्तः। अन्ते तत्र ग्रन्थकारस्य आशयः पठितः आसीत्। अतः क्रयविक्रयादिरूपे व्यवहारे वाणिज्यपदस्य प्रयोगः तत्कर्तुः निर्देशाय वणिक् शब्दप्रयोगश्च वरम् इति ग्रन्थकारस्य आशयः श्रावितः आसीत्। क्रयविक्रयादिव्यवहारे व्यापारशब्दः शिष्टैः प्रयुक्तः न स्यात् इति आशयः प्रकाशितः आसीत्। किन्तु प्राचीनेषु केषुचित् ग्रन्थेषु तथा प्रयोगः कृतः अपि दृश्यते। एकम् उदाहरणं दर्शयितुम् इच्छामि। पञ्चतन्त्रे लब्धप्रणाश नामके तन्त्रे घण्टोष्ट्रकथा इति काचित् कथा अस्ति। तस्यां कथायां विष्णुशर्मा लिखति, कश्चन रथकारः प्रतिवसति स्म। सः अतीव दारिद्र्योपहतः चिन्तितवान्, अहो दिगियं दरिद्रता अस्मद्गृहे, यतः सर्वोऽपि जनः स्वकर्मणि एव रतः तिष्ठति, अस्मदीयः पुनः व्यापारः न अत्र अधिष्ठाने अर्हति। अस्मदीयः व्यापारः अस्मिन् अधिष्ठाने सम्यक् न प्रवर्तते इति तस्य आशयः। कदाचित् प्रमादवशात् एकत्र उक्तं स्यात् इति चिन्तयामश्चेत् अग्रे पुनः वदति सः, तत् किम् अन्येन व्यापारेण, समीचीनः अयं व्यापारः। स उष्ट्रान् आनीय उष्ट्राणां पालनरूपं व्यापारं करोति सः। अनन्तरं वदति सः, तत् किम् अन्येन व्यापारेण, समीचीनोऽयं व्यापारः। अन्ते च वदति, नित्यमेव उष्ट्रीकरभाणां व्यापारं कुर्वन् सुखेन तिष्ठति। उष्ट्रीकरभाणां व्यापारं कुर्वन् सः रथकारः सुखेन तिष्ठति इति तस्यामेव कथायां चतुर्वारं व्यापारशब्दस्य क्रयविक्रयरूपे अर्थे एव प्रयोगः कृतः अस्ति। पञ्चतन्त्रस्य प्रयोगः अस्ति। एवमेव अन्येपि प्रयोगाः लभ्येरन्, किन्तु पञ्चतन्त्रस्य प्रयोगः अपि प्रामाणिकः न इति उच्यते चेत् वयं किमपि वक्तुं न शक्नुमः। अतः क्रयविक्रयरूपे अर्थेपि पञ्चतन्त्रादिषु ग्रन्थेषु प्रयोगः वर्तते इति प्रदर्शनमात्रे मम तात्पर्यं तद् मया कृतमस्ति। अग्रे गच्छामः। तावत् शुद्धिकौमुदी पुस्तके 92तमं पृष्ठं पश्यन्तु। तत्र अस्ति अग्रिमं वाक्यं, कश्चन साधुः ग्रामसीमायां निवसति स्म। कश्चन साधुः ग्रामसीमायां निवसति स्म। किं वक्तुम् इच्छति वक्ता इति चेत्, कश्चन यतिः सन्यासी
आगत्य ग्रामसीमायां निवसन् अस्ति। तद् सः वक्तुम् इच्छति, किन्तु वाक्यप्रयोगं कृतवान् अस्ति, कश्चन साधुः ग्रामसीमायां निवसति स्म। सन्यासी इति विरागी इति वा प्रयोगः शोभते। कश्चन सन्यासी अथवा कश्चन विरागी अथवा कश्चन विरक्तः आगत्य ग्रामसीमायां निवसति इति प्रयोगः वरम्। किमर्थम् इति चेत् साधुः नाम सभ्यः पुरुषः, साधुः नाम योग्यः पुरुषः, सत्पुरुषः। साधुशब्दः सन्यासिनः पर्यायपदं न। यः सन्यासी भवति सः साधुः नाम सज्जनः अपि भवति, किन्तु यः साधुः भवति सः सन्यासी एव भवेत् इति न नियमः। उत्तमस्वभाववान् सर्वोऽपि साधुः भवति। सन्यासी तो काम्यकर्म परित्यागी सर्वकर्म फलत्यागी च सः एव सन्यासी भवति। काम्यानां कर्मणां न्यासं सन्यासं कवयो विदुः इति भगवद्गीतायाम् उक्तमस्ति। एतादृशं न्यासं यः करोति सः भवति सन्यासी। एवं साधुत्वमिति व्यापकः धर्मः, बहुत्र भवितुमर्हति। सन्यासः तो व्याप्यः धर्मः। प्रापञ्चिकविषयेषु अनादरवान् विरागी इति उच्यते, सन्यासी इत्युक्ते। प्रकृतवाक्ये तु सन्यासी इति विरागी इति वा प्रयोगः शोभते। अतः ग्रामसीमायां कश्चन विरागी, कश्चन सन्यासी अथवा कश्चन विरक्तः वसति इति कथनमेव शोभते। कोशकारः हेमचन्द्रः एकः एव साधुर्जैने मुनौ वार्धुषिके सज्जनरम्ययोः इति वदति। तस्य दृष्ट्या साधुः नाम जैनमुनिः अपि। जैनमुनिः इति वक्तुं सः साधुशब्दस्यापि प्रयोगं करोति। अन्ये कोशकाराः तु साधुः इत्यस्य सज्जनादि अर्थमात्रं लिखितवन्तः दृश्यन्ते। अतः वयं तु तस्मिन् अर्थे विरक्त शब्दस्य वा विरागी शब्दस्य वा सन्यासी शब्दस्य वा प्रयोगं कुर्मः चेदेव वरं, न तु साधुः इति। ततः अग्रिमं वाक्यमस्ति। तस्य सांसारिकं जीवनं सुखमयं नास्ति। कश्चन गृहस्थः अस्ति, सर्वदा चिन्तामग्नः भवति। किमर्थं सः तथा अस्ति इति यदा विचारः प्रवर्तते तदा अन्यः वदति तस्य सांसारिकं जीवनं सुखमयं नास्ति। सांसारिकम् इति अस्थाने। तर्हि किं वक्तव्यम् इति चेत् कौटुम्बिकं जीवनम् इति प्रयोक्तव्यम्। तर्हि संसारशब्दः वा सांसारिकशब्दः वा संस्कृते नास्ति किम् इति यदि पृच्छ्यते सः शब्दः अपि अस्ति एव। कः अर्थः इति चेत् संसारः नाम इह प्रपञ्चः। माता पिता पुत्रादयः कुटुम्बशब्देन निर्दिश्यन्ते। एतस्मिन् वाक्ये
सुखाभावः उच्यते कौटुम्बिकजीवने। यः सांसारिकजीवने सुखं न पश्यति सः विरक्तः सन् संन्यासाश्रमम् अवलम्बते। यः कौटुम्बिकजीवने सुखं न पश्यति स तु खिद्यमानः सन्नपि सुखप्राप्तये पुनः प्रयतते। अतः कौटुम्बिकजीवनम् इति तु भिन्नं, सांसारिकं जीवनम् इति तु भिन्नमेव अस्ति। अतः तयोः पर्यायपदत्वेन प्रयोगः न उचितः इति ग्रन्थकारस्य आशयः। समीचीनम्। अग्रिमं वाक्यमस्ति, तस्य पत्नीपुत्रादयः परिवारजनाः नगरान्तरम् अगच्छन्। पत्नी अस्ति, पुत्री अस्ति, पुत्रः अस्ति, एवम् अन्ये सर्वे जनाः। पत्नीपुत्रादयः परिवारजनाः नगरान्तरम् अगच्छन्। अहमेव प्रवासार्थं कुत्रापि गच्छामि, एकं नगरं गच्छामि। तत्रत्याः कार्यकर्तारः पृच्छन्ति, परिवारजनाः नागताः किम्, पत्नीपुत्रादयः नागताः किम् इत्यर्थे परिवारजनाः नागताः किम्। एवमेव कञ्चित् पृच्छामः, भवतः परिवारः कुत्र तिष्ठति, पत्नीपुत्रादयः इत्यर्थे। किन्तु तस्मिन् अर्थे परिवारजनाः इति शब्दप्रयोगः अनुचितः। किं वक्तव्यं तर्हि, कुटुम्बजनाः इति प्रयोक्तव्यम्। परिवारः कुटुम्बम् अथवा कुटुम्बः लिङ्गद्वयेपि अस्ति। एतौ द्वौ समानार्थकौ न। संस्कृतभाषायां परिवारः नाम परिजनाः, सेवकादीनां गणः। तस्मात् पत्नीपुत्रादयः न परिवारजनाः अपि तु कुटुम्बजनाः। अतः एव निमन्त्रणपत्रादिषु सकुटुम्बं सपरिवारम् आगन्तव्यम् इति मुद्रणं क्रियते। कुटुम्बं तथैव परिवारश्च समानः चेत् सकुटुम्बम् आगच्छन्तु इति निमन्त्रणं पर्याप्तं। किन्तु निमन्त्रणावसरे वयं सकुटुम्बं सपरिवारम् आगच्छन्तु इति पृथक् पृथक् कुटुम्बशब्दमपि परिवारशब्दमपि लिखामः। एवं लेखनस्य परम्परा अस्ति। तस्य कः अर्थः, कुटुम्बः भिन्नः, परिवारः भिन्नः। तस्मात् स्पष्टं यत् परिवारः कुटुम्बात् भिन्नः इति। देशे बहुत्र कुटुम्बम् अथवा कुटुम्बः परिवारशब्देन निर्दिश्यते इतरभाषासु। तस्य प्रभावकारणतः संस्कृतेनापि अस्माभिः तथा कथ्यमानं स्यात्। किन्तु संस्कृते तु कुटुम्बशब्दस्य प्रयोगः एव वरम्। अग्रिमं वाक्यम् अस्ति, ज्येष्ठान् द्रष्टुं रिक्तहस्तेन मा गच्छ। कश्चन बालः अथवा युवा ज्येष्ठानां दर्शनार्थं प्रतिष्ठते, प्रस्थानं करोति। तदा अन्यः तं वदन्नस्ति, ज्येष्ठान् द्रष्टुं रिक्तहस्तेन मा गच्छ। किमपि नयतु, फलानि नयतु, पुष्पाणि नयतु, उपायनरूपेण वा समर्पणार्थं वा यत्किञ्चित् नयतु इति वदन्नस्ति। रिक्तहस्तेन इति अस्थाने प्रयोगः। तर्हि किं वक्तव्यम् इति चेत्,
रिक्तहस्ततया इति प्रयोक्तव्यम्। तवाक्यं किं भवति? ज्येष्ठान् द्रष्टुं रिक्तहस्ततया मा गच्छ इति वाक्यं प्रयोक्तव्यं भवति। किमर्थम् इति चेत् चिन्तनं क्रियते। रिक्तः हस्तः रिक्तहस्तः। गमनक्रियायां हस्तस्य न करणत्वं। करणे तृतीया अस्ति, हस्तस्य तु न करणत्वम्। अतः रिक्तहस्तेन इति तृतीयान्तं पदम् अनन्वितं तिष्ठति। क्रियया सह सम्यक् अन्वयः न भवति। रिक्तः हस्तः यस्य सः इति विग्रहः वक्तुं शक्यः रिक्तहस्तपदस्य। तदा तु रिक्तहस्तः स्यात् कर्ता। कर्तरि प्रयोगत्वात् अत्र कर्तुः प्रथमा। तद्विशेषणस्यापि प्रथमा एव स्यात्, न तु तृतीया। ज्येष्ठान् द्रष्टुं रिक्तहस्तेन मा गच्छ इति वाक्ये कर्तृपदम् उक्तं नास्ति। त्वं मा गच्छ इति अध्याहारः करणीयः। त्वम् इति कर्ता। कर्तरि प्रयोगात् अत्र कर्तुः प्रथमा। तद्विशेषणस्यापि प्रथमा एव स्यात्, न तु तृतीया। त्वं रिक्तहस्तः मा गच्छ इति वक्तुं शक्यते। रिक्तहस्तेन इति न वक्तव्यम्। अतः रिक्तहस्तः इति बहुव्रीहि समासोपेतं पदं कर्तुः विशेषणं भवितुमपि न अर्हति। कर्ता तु प्रथमाविभक्तौ अस्ति, तस्मात् कारणात्। क्रियायां तु धर्मपरः शब्दः अन्वेति। रिक्तहस्तस्य भावः रिक्तहस्तता। तस्य तृतीयान्तत्वेन क्रियायाम् अन्वयः। अतः रिक्तहस्ततया इति प्रयोगः एव साधुः। अतः भवता अथवा त्वया रिक्तहस्ततया न गन्तव्यम्। त्वं रिक्तहस्ततया मा गच्छ इति प्रयोगः करणीयः। यदि रिक्तहस्तेन इति प्रयोक्तव्यम् एव इति तीव्रेच्छा अस्ति, तर्हि कर्मणि प्रयोगः अवलम्ब्यताम्। यथा ज्येष्ठान् द्रष्टुं रिक्तहस्तेन न गन्तव्यम्। रिक्तहस्तेन न गन्तव्यम्। रिक्तहस्तः जनः अस्ति, तेन जनेन न गन्तव्यम् इत्यर्थे रिक्तहस्तेन न गन्तव्यम् इति साधयितुं शक्यते। किन्तु एतदत्र स्मर्तव्यं यत् वक्ता यदि पुमान् भवति तदा एव एतद्वाक्यं सम्भवति। तदा स्त्री भवति तदा तु वाक्यं रिक्तहस्तया न गन्तव्यम् इति प्रयोगः स्यात्, न तु रिक्तहस्तेन। एवं ग्रन्थकारस्य आशयः अस्ति। परन्तु अस्मिन्नपि विषये रिक्तहस्तेन इति कर्तरिप्रयोगे अपि प्राचीनैः प्रयोगः कृतः दृश्यते। किञ्चित् चिन्तनीयमस्ति। यथा प्रसिद्धं सुभाषितमस्ति, अग्निहोत्रं गृहं क्षेत्रं गर्भिणीं वृद्धबालकौ रिक्तहस्तेन नोपेयात् राजानं देवतां गुरुम्। एतान् सर्वान् द्रष्टुं यदा गम्यते तदा यः गन्ता अस्ति सः रिक्तहस्तेन न उपेयात्। प्रयोगस्तु कर्तरिप्रयोगः एव अस्ति, रिक्तहस्तेन इत्यस्ति। कथम् अस्य साधुत्वं वक्तव्यम् अहं न जानामि। एतादृशाः प्रयोगास्तु सन्ति इति प्रदर्शनमात्रं मम
उद्दिष्टमासीत् कृतवान् अस्मि। अग्रे गच्छामः। अनन्तरमस्ति एषः कोशः कोशः उत्तमः अस्ति। प्रथमं यदुच्चारितं तत्र मूर्धन्य षकारोपेतं रूपं कोशः। अनन्तरम् उच्चारितं रूपमिदस्ति तत्र तालव्यः षकारः कोशः। अतः एषः कोशः कोशः उत्तमः अस्ति। कोशः कोशः इति उभयथा अपि साधु। किमर्थम् इति चेत् निष्कर्षार्थकः कुशधातुः। कुशधातुः घञ् प्रत्ययः कोशः इति रूपं मूर्धन्यः षकारः। कोशकारैः तालव्यषकारोपेतं रूपमपि दर्श्यते। अमरकोशः केषुचित् कोशेषु तालव्यषकारोपेतं रूपमेव शीर्षकत्वेन प्रयुक्तमस्ति। अतः तस्मात् तालव्यषकारोपेतम् अपि रूपं साधु एव। कथम् इति चेत् अमरकोशस्य सुधाव्याख्याने लिख्यते कुश संश्लेषणे इति धातु। तालव्यषकार सहितः धातुः कुश संश्लेषणे। तालव्याः मूर्धन्याश्च एते इत्यधिकरणे अधिकारे कोशविशदौ च इति शभेदः इति लिखितमस्ति अमरकोशस्य सुधाव्याख्याने। अतः कोशः कोशः रूपद्वयमपि सिद्ध्यति। अनन्तरम् अन्यः विशेषः नाम नपुंसकलिङ्गः अपि अयं शब्दः दृश्यते। तस्मात् कोशं कोशम् इति रूपमपि साधु। तस्मात् कारणात् रूपचतुष्टयमिदानीं सिद्धमभवत्। कोशः कोशः कोशं कोशं चतुर्विधं रूपमपि वयं प्रयोक्तुम् अर्हामः। अग्रिमः शब्दः अस्ति, वाक्यमस्ति कृषिकः कृषकः क्षेत्रे कृषिं करोति। उभयत्रापि मूर्धन्यषकारस्य एव प्रयोगः कृतः अस्ति, किन्तु प्रथमं तु कृषिकः इकारोपेतं रूपं प्रयुक्तम् अस्ति। द्वितीयं तु कृषकः अकारोपेतः षकारः तत्र प्रयुक्तः अस्ति। कृषिकः कृषकः क्षेत्रे कार्यं करोति। कृषिकः कृषकः इति रूपद्वयमपि साधु। किमर्थम् इति चेत् कृषविलेखने इति धातुः त्वनु प्रत्यये कृषकः इति रूपं सिद्धं भवति। सः एव धातुः किकन् प्रत्ययः भवति चेत्, किकन् इति अन्यः प्रत्ययः, सः प्रत्ययः भवति चेत् कृषिकः इति रूपं सिद्धं भवति। अतः कृषिकः इत्यपि साधु, कृषकः इत्यपि साधु। अग्रिमं वाक्यमस्ति एतत् सदृशमेव किञ्चित्। गणपतेः वाहनं मूषकः मूषिकः। मूषकः अकारसहितः मूर्धन्यषकारः, मूषिकः इकारसहितः मूर्धन्यः षकारः तत्र अस्ति।
अत्र मूषकः मूषिकः इति उभयम् अपि किमर्थम् इति चेत् स्थेयार्थकस्य मुषधातोः मुषस्थेये इति धातुः तस्य धातोः नुल् प्रत्यये कृते मूषकः इति रूपं सिद्धं भवति। तस्य एव धातोः इत्यापि मूषिकः इत्येव अर्थः। अतः यः मूषकः अस्ति तं वक्तुं त्रयः शब्दाः मूषकः मूषिकः अथवा मूषः इत्यपि वक्तुं शक्यते। अग्रिमः शब्दः अस्ति एषः नारिकेलः उन्नतः अस्ति नालिकेरः उन्नतः अस्ति। नारिकेलः नालिकेरः प्रथम शब्दे नारी रि आरंभे अस्ति अनन्तरं केलः तत्र लकारः अस्ति। द्वितीय शब्दे नालिकेरः लकारः आरंभे अस्ति रकारः अन्ते अस्ति। नारिकेलः नालिकेरः इति उभयमपि साधु। किमर्थम् इति चेत् नार्याः नाम वनितायाः केलः इव केलः यस्य इति विग्रहे पृषोदरादित्वात् नारिकेलः इति रूपं साधु। नारी शब्दः अस्ति अनन्तरं केल शब्दः अस्ति। नार्याः केलः केल शब्दस्य गमनं वलनम् इत्यादिकं तद्वत्। अतः नार्याः केलः इव केलः यस्य सः नारीकेलः पुनः पृषोदरादित्वात् तत्र पठितत्वात् ह्रस्वोऽपि तत्र उक्तः अस्ति नारिकेलः इति रूपं सिद्धं भवति। पुनः रलयोः अभेदात् नालिकेरः इत्यादि रूपमपि सिद्ध्यति। रलयोरभेदः अस्ति तस्मात् कारणात् तदपि रूपं सिद्धं भवति। अत्र नारिकेलः वृक्षवाची तस्मात् पुंस्त्वं युक्तम् अस्ति। फलवाचित्वे तु नपुंसकता। नारिकेलं पूर्वम् आरम्भे एव एषः विषयः चिन्तितः अस्ति। आम्रः इति वदामः चेत् वृक्षः, आम्रम् इति वदामश्चेत् फलम् इत्यर्थः। एवमेव नालिकेरः अथवा नारिकेलः इति उच्यते चेत् वृक्षः, नारिकेलं नालिकेरम् इति उच्यते चेत् फलम् इति अर्थः अवगन्तव्यः। अग्रिमं वाक्यमस्ति सैनिकः प्रतीकाराय प्रयतते। प्रथमं प्रतिकारः इति शब्दः तकारस्य अनन्तरम् इकारः ह्रस्वः प्रयुक्तः अस्ति। द्वितीयः शब्दः अस्ति प्रतीकारः तकारस्य अनन्तरं दीर्घः ईकारः तत्र प्रयुक्तः अस्ति। प्रतिकारः प्रतीकारः प्रतिकारः प्रतीकारः इति उभयमपि साधु एव। उभयमपि साधु। करणार्थकस्य कृञ् धातोः डुकृञ् करणे इत्येव धातुः तस्य धातोः घञ् प्रत्यये सति प्रतिकारः इति रूपम्। प्रति इति उपसर्गः डुकृञ् करणे धातुः घञ् प्रत्ययः प्रतिकारः इति रूपम्। उपसर्गस्य घञ्यमनुष्ये बहुलम् इति सूत्रेण दीर्घः भवति। दीर्घः भवति चेत् प्रतीकारः तस्मात् प्रतीकारः इत्यपि रूपम्। प्रतिकारः प्रतीकारः। एवमेव
परिवाहः परिवाहः तत्रापि रूपद्वयमस्ति परिवाहः परिवाहः इत्यपि रूपमस्ति। अनन्तरमस्ति हनुमान् हनुमान् रामस्य परमभक्तः। प्रथमं हनुमानिति ह्रस्व उकारोपेतं रूपम् उच्चारितमस्ति। अनन्तरं हनुमानिति दीर्घ ऊकारोपेतं रूपम् उच्चारितम् अस्ति। एतत् द्वयमपि हनुमानिति हनुमानिति उभयथा अपि साधु। सः शब्दः हनुमान् अथवा हनुमान् इति शब्दः कथं निष्पन्नः इति चेत् हनुः इति उकारान्तं पदं हनुः उकारान्तं पदम् अस्ति। हन धातोः औणादिके उप्रत्यये हनुः इति रूपम्। तस्यैव धातोः औणादिकः ऊञ् प्रत्ययः अपि भवति। तदा हनुः इति रूपम्। हनुः अस्य अस्ति इति हनुमान्, हनुः अस्य अस्ति इति हनुमान्। तर्हि अस्माकं सर्वेषामपि हनुः अस्ति एव, वयं किमर्थं हनुमन्तः न भवेम इति पृच्छ्यते चेत् श्रीमद्रामायणस्य उत्तरकाण्डस्य कथा स्मर्तव्या। हनुमान् यदा शिशुः आसीत् सः चन्द्रसूर्यबिम्बं दृष्ट्वा फलमिति मत्वा ग्रहीतुं तत्र धावितवान्। देवेन्द्रः आगत्य वज्रायुधेन तस्य मुखे प्रहारं दत्तवान्। तस्य हनुः एवम् अग्रे आगतं। तस्य हनुः वैशिष्ट्यं प्राप्नोत्। तस्मात् कारणात् एव विशिष्टं हनुः विशिष्टः हनुः यस्य सः हनुमान् उच्छूनमभवत्। तस्मात् कारणात् एव विशिष्टहनुसहितः सः अभवत्। तस्मात् कारणात् सः हनुमान्। हनु इति स्वीक्रियते चेत् हनुमान् इति कथां वयं जानीमः एव। उभयतापि हनुमानिति हनुमानिति उभयतापि प्रयोगः प्राचीनेषु ग्रन्थेषु दृश्यते। यथा रामायणे सुन्दरकाण्डे मत्करोत्सृष्टवज्रेण हनुस्तस्य तदा क्षतः नाम्नैष हरिशार्दूलः भविता हनुमानिति। एषः कपिशार्दूलः इतः परं हनुमान् इति प्रथितः भविष्यति इति वचनं श्रीमद्रामायणे उत्तरकाण्डे एव अस्ति। अतः हनुमान् इति शब्दः। अहं केशरिण क्षेत्रे वायुना जगदायुना जातः कमलपत्राक्ष हनुमान् नाम वानरः। हनुमान् इति महाभारतस्य प्रयोगः। रामायणेपि हनुमान् इति प्रयोगः अस्ति एव। ततो हनुमान् दशकण्ठनीतां सीतां विचेतुं पथिचारणानां महेन्द्रशैलस्य खगेन्द्रवेगः प्रस्थादुदस्थात् प्रथमानवेगः इति चम्पूरामायणे प्रयोगः अस्ति हनुमान् इति। हनुमान् इति बहुत्र प्रयोगः अस्ति एव। अतः हनुमान् इति हनुमान् इति उभयथापि शुद्धमेव। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति इति वयं सर्वेपि वदामः एव। तत्र हनुमन्तम् इति प्रयोगः अस्ति। अतः हनुमान् हनुमान् द्वयमपि शुद्धमेव। अग्रिमं वाक्यमस्ति तस्य मध्यमाङ्गुली अथवा मध्यमाङ्गुलिः दीर्घा अस्ति। प्रायः सर्वेषामपि
मध्यमाङ्गुली अथवा मध्यमाङ्गुलिः एव दीर्घा भवति। एकत्र अङ्गुली इति ईकारान्तशब्दः प्रयुक्तः अस्ति, अन्यत्र अङ्गुलिः इति इकारान्तशब्दः प्रयुक्तः अस्ति। मध्यमाङ्गुली अथवा मध्यमाङ्गुलिः दीर्घा अस्ति, उभयत्रापि स्त्रीलिङ्गशब्दः एव। अङ्गुलिः अङ्गुली इति उभयथा अपि साधु। अङ्गुलिः इत्यत्र उलिच् प्रत्ययः, तस्यैव विकल्पेन नीप् अपि भवति। नीपि सति अङ्गुली इति रूपं सिद्धं भवति। प्रयोगः प्रदर्श्यते। प्रयोगः यथा उद्वेजयति अङ्गुलिपार्ष्णिभागान्। कुमारसम्भवे कालिदासस्य प्रयोगः अस्ति। अङ्गुलिपार्ष्णिभागान् उद्वेजयति। अङ्गुलिपार्ष्णिभागान्, अङ्गुलेः पार्ष्णिभागः अङ्गुलिपार्ष्णिभागः इत्युक्ते अङ्गुलिशब्दः अत्र गृहीतः अस्ति। सः एव कालिदासः रघुवंशमहाकाव्ये लिखति, त्याज्यो दुष्टः प्रियोऽप्यासीत् अङ्गुलीवोरगक्षत। दिलीपस्य गुणकीर्तनवेलायाम् एषः श्लोकः तेन उक्तः अस्ति। तस्य यदि कश्चन दुष्टः अस्ति चेत्, सः दुष्टः अस्ति चेदपि सः त्याज्यः एव आसीत्। कथमिव इति चेत् उरगक्षत अङ्गुली इव। सर्पेण दष्टा अङ्गुली प्रिया अस्ति चेदपि कर्तयित्वा क्षेपणीया एव, क्षिप्यते एव। किमर्थं? यदि तथा न क्रियते विषं शरीरे सर्वत्र प्रवहति। अतः उरगक्षता अङ्गुली यथा त्याज्या भवति, तथा दुष्टः जनः अस्ति चेत् सः प्रियः अस्ति चेदपि तस्य दिलीपस्य त्याज्यः एव आसीत्। अस्मिन् प्रसंगे अङ्गुली ईकारान्त अङ्गुली शब्दः प्रयुक्तः अस्ति। उत्तमाः शास्त्रज्ञाः विद्वांसः देशे अङ्गुलिमेयाः एव दृश्यन्ते, अङ्गुलिगणनीयाः इति वयं वदामः। तत्र सर्वत्र अङ्गुलिशब्दः ह्रस्वः, अङ्गुलिशब्दः, अङ्गुलिगणनीयाः, अङ्गुलिमेयाः। एवम् अङ्गुली इति दीर्घसहितशब्दः अपि अस्ति एव, स्मारम्। एवमेव व्यवहारे श्रूयमाणानां बहूनां शब्दानां रूपद्वयं रूपत्रयं वा क्वचित् श्रूयते। तानि रूपाणि यथा संभवम् ऊह्यानि। कानिचित् एतादृशानि रूपाणि दर्शितानि, रूपद्वयं रूपद्वयं भवति, तत्सर्वं दर्शितम् अभवत्, अस्माभिः ऊह्यानि अन्यानि। अग्रिमं वाक्यमस्ति, बालकः प्रतिनित्यं चलनचित्रं पश्यति। प्रतिनित्यं चलनचित्रं पश्यति। प्रतिनित्यम् इति अस्थाने, प्रतिदिनम् इति वक्तव्यम्। नित्यशब्दः दिनपर्यायः न, तन्नाम नित्यदिनयोः अभेदार्थकता नास्ति। नित्यपदस्य नियत शाश्वत इत्यादयः अर्थाः सन्ति। नियतं भवं नित्यम् इति भाष्योक्तिः। त्यब्नेर्ध्रुव इति वक्तव्यम् इति वार्तिकम्। अव्ययात्यप् इति सूत्रे। तस्मादेव यत् प्रतिदिनं न भवति तदपि नित्यशब्देन निर्दिश्यते। नियतं भवति इति कृत्वा
एकादश्युपवासादयः अत्र उदाहरणानि। पृष्ठसंख्या 96 नित्यकर्म शब्देन निर्दिश्यमानानि कानिचन कर्माणि प्रतिदिनं प्रवर्तन्ते इत्यतः नित्यदिनयोः अभेदः इति भ्रमः केषाञ्चित्। अतः प्रतिदिनम् इति प्रयोगः एव उचितः। प्रतिनित्यम् इति न वक्तव्यं, प्रतिदिनम् इत्येव वक्तव्यम्। अतः नित्योपयोगीनि वस्तूनि इत्यस्य स्थाने दैनन्दिनोपयोगीनि वस्तूनि इति प्रयोगः युज्यते इति ग्रन्थकारस्य आशयः। किन्तु नित्यशब्दोपि दिनम् इत्यर्थे बहुत्र प्रयुक्तं दृश्यते। यथा मया इदमिदानीम् उदाहृतं पञ्चतन्त्रस्य प्रयोगः, तस्यामेव कथायाम् एवं रथकारोऽपि नित्यमेव उष्ट्रीकरभव्यापारं करोति, प्रतिदिनं करोति इत्यर्थे एव अस्ति। सः नित्यमेव दुग्धं गृहीत्वा प्रतिदिनं दुग्धं गृह्णाति इत्यर्थे एव नित्यशब्दस्य प्रयोगः कृतः अस्ति। तथैव नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते इति सुभाषितेपि नित्यं वृद्धोपसेविनः, यः प्रतिनित्यं वृद्धानाम् उपसेवनं करोति तस्य आयुः इत्यादिकं वर्धते इति सुभाषितेपि प्रयोगः कृतः दृश्यते। किन्तु ग्रन्थकारस्तु अभिप्रैति नित्यशब्दस्य दिनशब्दस्य च समानार्थकत्वं नास्ति इति सः अभिप्रैति। भवतु। अनन्तरमस्ति कनीयस् शब्दः। पाण्डवेषु सहदेवः कनीयः। कनीयः इति अपशब्दः। तर्हि किं वक्तव्यं? कनीयान् इति प्रयोक्तव्यम्। कनीयस् इति सकारान्तः शब्दः। तस्य प्रथमाविभक्तौ एकवचनान्तं रूपं तु कनीयान् इति भवति। युवशब्दात् ईयसुन् प्रत्यये कृते सति उगिदचाम् इत्यनेन नुम् प्रत्ययः भवति। सान्तमहतः इत्यादिना दीर्घः भवति। संयोगान्तस्य लोपः इत्यनेन सकारलोपः भवति। सुलोपस्तु हलन्याभ्यां दीर्घात् इति सूत्रेण कनीयः शब्दः अकारान्तः इति तो भ्रमः एव। अतः यदा कदापि एषः मत्तः अपि कनीयः इति न वक्तव्यम्। एषः मत्तः अपि कनीयान् इत्येव प्रयोगः करणीयः। स्त्री चेत् कनीयसी इति भवति। प्रायः तत्र कस्यापि भ्रमः न भवति। तो कनीयः इति केचन वदन्ति। तो जागरूकैः भवितव्यं। पुल्लिङ्गे चेत् कनीयान् इति रूपस्य प्रयोगः करणीयः। एतावता अद्यतनं पाठं समापयामि। नमो नमः।